ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृद्विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः अखिलागमसञ्चारक श्रीकृष्णाख्यं परं महः ध्यात्वा गोवर्धनसुधीस्तनुते न्यायबोधिनीम्। यद्विषयकत्वेन ज्ञानस्य अनुमिति तत्करणान्यतर प्रतिबन्धकत्वं तत्त्वम् इति दोषसामान्यलक्षणम् इत्येतावत्पर्यन्तं जातम्। तत्र हेतौ दोषज्ञाने सति अनुमितिप्रतिबन्धः तत्करणप्रतिबन्धो वा जायते। पूर्वमुक्तं खलु केचन दोषाः अनुमितिं प्रतिबध्नन्ति, नाम दोषज्ञानानि इति वा वक्तव्यं। तत्र केषाञ्चित् ज्ञानेन तत्र साक्षात् परामर्शः प्रतिबध्यते। यथा व्यभिचारज्ञानेन परामर्शस्य प्रतिबन्धो भवति। साध्याभाववद् अवृत्तित्व अवृत्तिहेतुमान् पक्षः इति परामर्शे हेतुः साध्याभाववद्वृत्तिः इति निश्चयस्य तत्र प्रतिबन्धकत्वम् इति व्याप्तिज्ञानप्रतिबन्धकत्वं। क्वचित् बाधः इति यदा उच्यते तदा पक्षसाध्याभाववान् इति भवति बाधः। तच्च ज्ञानं पक्षसाध्यवान् इति अनुमितिं साक्षात् प्रतिबध्नाति। तदेव उच्यते हेतौ दोषज्ञाने सति अनुमितिप्रतिबन्धः तत्करणप्रतिबन्धो वा जायते। अतः वादिनिग्रहार्थं वादिना उद्भावितहेतौ दोषोद्भावनार्थं दुष्टनिरूपणम् इति भावः। तत्र यदा कथा इति उच्यते, कथा नाम नानावक्तृकपूर्वोत्तरवाक्यसन्दर्भः इति उच्यते। नाम वादः जल्पः वितण्डा इति तिस्रः कथाः नैयायिकमतानुसारेण। तत्र वादी प्रतिवादी नाम एकः पक्षः नाम पक्ष प्रतिपक्षौ इति नाम पक्षी प्रतिपक्षी इति तत्र द्वौ भवतः। नाम एकः एकं पक्षं गृह्णाति, अपरः तद्विपरीतपक्षं गृह्णाति एकस्मिन्नेव विषये। तदा यदा वादः इति ज्ञायते खलु, वादः इति उच्यते, तत्र जल्पः वितण्डा इति द्वेधा नाम नाम कथाद्वये तु विजयः एव मुख्यप्रयोजनं भवति। नाम प्रतिपक्षिणः तत्र निरासः कार्यः। नाम स्वपक्षस्थापनं वा स्थापनेन वा अथवा परपक्षविदलनेन वा नाम एकस्य तत्र जयः अपेक्षते। नाम सर्वदा तत्र यत्नः जयार्थं यत्नः तत्र भवति। तत्र एते हेत्वाभासाः निग्रहस्थानेषु परिगणिताः। निग्रहस्थानं नाम किम् इत्युक्तौ निग्रहः नाम वादिनः पराजयः इति भवतु, नाम इति स्थापयन्तु निग्रहः इति। तस्य स्थानं नाम तस्य ज्ञापकं लिङ्गम् इदं भवति, नाम प्रयोजकं। नाम प्रतिपक्षिणः अपजये तदेव निग्रहः इत्युच्यते। अपजये प्रयोजकाः केचन हेतवः अथवा भवन्ति, तेषामेव निग्रहस्थानम् इति संज्ञा शास्त्रे। तेषु हेत्वाभासाः अपि परिगणिताः भवन्ति। नाम यदा प्रतिवादिनः हेतौ एतेषु हेत्वाभासेषु यदि कश्चित् दोषः उद्भावयितुं शक्यः तदा प्रतिवादिनः पराजयः भवति। यतः तेन प्रयुक्तः हेतुः, यदा दोषः अस्ति चेत् हेतुर्दुष्टः, तर्हि दुष्टेन हेतुना सः न स्वयं स्वीयं पक्षम् उपस्थापयितुम् अर्हति, शक्नोति इत्यतः प्रतिवादिनः तत्र पराजयः भवति इत्यतः इदं निग्रहस्थानं तत्र प्रयोजकं भवति। तदेव अत्र उच्यते। हेतौ हेतौ दोषज्ञाने सति अनुमितिप्रतिबन्धो वा जायते। अनुमिति करणप्रतिबन्धः नाम परामर्शस्य वा प्रतिबन्धः। परामर्शस्य प्रतिबन्धः भवति चेत् अनुमितिर्न भवति इत्येव अर्थः। तर्हि स्वीयपक्षस्य उपस्थापनेवेव प्रतिवादिना कर्तुं नैव शक्यते। तेन किं भवति, अतः वादिनः निग्रहार्थं नाम पराजयार्थं वादिना उद्भावितहेतौ, वादिना यः स्वपक्षस्य उपस्थापनार्थं हेतुः गृहीतः तस्मिन् हेतौ
दोषोद्भावनार्थं दोषः उद्भावनीयः दोषोद्भावनार्थं दुष्टनिरूपणं प्रकृते दुष्टानां निरूपणम् अत्र क्रियते दुष्टानां नाम किं सव्यभिचार विरुद्ध सत्प्रतिपक्षाः सिद्धबाधिताः हेत्वाभासाः इति दुष्टहेतूनां खलु अत्र निरूपणं क्रियते इत्युक्तं तर्हि दुष्टहेतूनां निरूपणं कुत्र उपयुज्यते कुत्र तस्य विनियोगः अस्ति इति तत्र उपपादयति अत्र प्रथमः अस्ति सव्यभिचारः इति दोषः सः त्रिविधः सव्यभिचारं विभज्य दर्शयति इति किं सव्यभिचारो नैकान्तिकः अनैकान्तिकः सव्यभिचारः सत्रिविधः साधारण असाधारण अनुपसंहारि भेदात् साधारण असाधारणं नाम साधारणः सव्यभिचारः असाधारणः सव्यभिचारः अनुपसंहारी च सव्यभिचारः इति त्रेधा सव्यभिचारस्य गणना तत्र साध्या भाववद्वृत्तिः साधारणः इति साध्या भाववद्वृत्तिः हेतुः साधारणः साधारण सव्यभिचार दोषेण दूषितः हेतुः साधारणः साध्याभाववद् वृत्तिः इदं ज्ञायते पूर्वं किञ्चित् तस्य निरूपणं कृतमासीत् यथा पर्वतो वह्निमान् प्रमेयत्वात् पर्वतः वह्निमान् प्रमेयत्वात् प्रमेयत्वेन हेतुना पर्वते वह्निः कश्चित् साधयितुं प्रवर्तते तर्हि अत्र उपपद्यते वा इदम् इति आदौ अस्माभिश्चिन्तनीयं न सम्भवति यथा अत्र प्रमेयत्वरूपहेतौ वह्न्यभाववद्वृत्तित्वरूप व्यभिचारे ज्ञाते व्यभिचारः नाम कः साध्याभाववद्वृत्तित्वं व्यभिचाररूपः दोषः साध्याभाववद्वृत्तित्वरूप दोषेण दूषितः हेतुः सव्यभिचारी व्यभिचारी भवति सः व्यभिचारः व्यभिचारी अतिव्याप्तिः अतिव्याप्तम् इति यथा उक्तं तद्वदेव प्रकृतेपि व्यभिचारः दोषः तादृशदोषदूषितः हेतुः व्यभिचारी भवति साध्या यदा हेतौ वह्न्यभाववद्वृत्तित्वं कुत्र हेतौ प्रमेयत्वरूप हेतौ वह्न्यभाववद्वृत्तित्वम् इदानीं पश्यन्तु प्रमेयत्वं कुत्र अस्ति प्रमेयत्वं कुत्र कुत्र अस्ति सर्वत्र अस्ति सर्वत्र अस्ति अतः वह्न्यधिकरणे यथा प्रमेयत्वम् अस्ति तद्वदेव वह्न्यभावाधिकरणेपि प्रमेयत्वम् अस्ति अतः प्रमेयत्वरूप हेतुः साध्याभाववत् साध्याभावः नाम प्रकृते वह्न्यभावः वह्न्यभाववत् किं निर्वह्नि जलह्रदादि जलह्रदादौ अपि प्रमेयत्वम् अस्ति अतः वह्न्यभाववन्निरूपित वृत्तित्वं वह्न्यभावनिष्ठ आधेयता निरूपित अधिकरणतावन्निष्ठ अधिकरणता निरूपित आधेयता इदं प्रमेयत्वे अस्ति इत्यतः यदि प्रमेयत्वं वह्न्यभाववद्वृत्ति इति ज्ञायते तदेव उच्यते प्रमेयत्वरूप हेतु वह्न्यभाववद्वृत्तित्वरूप व्यभिचारे ज्ञाते वह्न्यभाववदवृत्तित्वरूप व्याप्तिज्ञान प्रतिबन्धः फलं नाम प्रमेयत्वं वह्न्यभाववद् अवृत्ति इदं वह्न्यभाववद् अवृत्तित्वम् इदं पूर्वपक्षव्याप्तिः पूर्वं पूर्वपक्षव्याप्तिरागतः साध्याभाववद् अवृत्तित्वम् इति सर्वमुक्तं तत्र साध्यतावच्छेदक सम्बन्धावच्छिन्न साध्यतावच्छेदक धर्मावच्छिन्न किं प्रतियोगिताक प्रतियोगितावच्छेदकावच्छिन्न प्रतियोगितावच्छेदक सम्बन्धावच्छिन्न वैयधिकरण्यावच्छिन्न इत्यादिकं तत्र पूर्वमुक्तं किञ्चित् तत् स्मर्तव्यम् इदानीं तर्हि प्रकृते व्याप्तिः कीदृशव्याप्तिर्गृहीता पूर्वपक्षव्याप्तिमादाय प्रकृते समन्वयः क्रियते सिद्धान्तव्याप्तिमादाय अपि अन्यरीत्या कर्तुं शक्यते तदन्यत् अनन्तरं पश्यामः आदौ अस्य प्रमेयत्वं यदि पर्वतो वह्निमान् प्रमेयत्वादित्यत्र प्रमेयत्वेन हेतुना वह्निः साधनी वह्नेः साधनं तत्र अभीप्सितं तर्हि प्रमेयत्वे व्याप्तिरस्ति इति वक्तव्या व्याप्तिज्ञानं विना परामर्शः न भवति परामर्शेण विना तत्र अनुमतिर्नैव जायते तर्हि तत्र पूर्वपक्षव्याप्तिः कथं स्यात् वह्न्यभाववद् अवृत्तित्वम् अवृत्तिः प्रमेयः अथवा वह्न्यभाववद् अवृत्तिः प्रमेयः अथवा प्रमेयत्वं वह्न्यभाववद् अवृत्ति इति क्षम्यतां प्रमेयः इति नास्ति प्रमेयत्वम् इत्येव वक्तव्यं प्रमेयत्वं वह्न्यभाववद् अवृत्ति इति ज्ञानम् अपेक्षते तज्ज्ञानं परामर्शज्ञाने उपयुज्यते तर्हि तद्वत्ता बुद्धिं प्रति तदभाववत्ता निश्चयमुद्रया इति पूर्वं यदुक्तं तदत्र स्मर्तव्यं तथा च प्रमेयत्वं वह्न्यभाववद् अवृत्ति इति ज्ञानं प्रति प्रमेयत्वं वह्न्यभाववद् वृत्ति इति ज्ञानं प्रतिबन्धकं कया मुद्रया
तद्वत्ता बुद्धिं प्रति तदभाववत्ता निश्चयमुद्रया प्रतिबन्धकः। अतः अनेन व्यभिचार ज्ञानेन कस्य प्रतिबन्धो भवति? प्रमेयत्वं मन्यभाववद् वृत्ति इति व्यभिचार ज्ञानेन व्याप्ति प्रतिबन्धः। प्रमेयत्वं मन्यभाववद् अवृत्ति इति ज्ञानस्य प्रतिबन्धः फलं। फलं नाम प्रतिबन्धः एव तत्र फलं, कार्यमित्यर्थः। तर्हि इदानीम् अस्य किं समन्वयः अत्र जातं। तर्हि इदमेव सामान्यलक्षणेपि अस्ति, तदपि द्रष्टव्यं। यद्विषयकत्वेन ज्ञानस्य अनुमिति तत्करणान्यतर प्रतिबन्धकत्वं तत्त्वमित्यत्रापि अस्ति। यद्विषयकत्वेन नाम प्रमेयत्वं वन्यभाववद्वृत्ति इति अथवा वन्यभाववद्वृत्तिप्रमेयत्वविषयकत्वेन ज्ञानस्य कीदृशज्ञानस्य? प्रमेयत्वं वन्यभाववद् वृत्ति इति ज्ञानस्य अनाहार्य अप्रामाण्य ज्ञान अनास्कन्दित निश्चयात्मक ज्ञानस्य प्रमेयत्वं मन्यभाववद् अवृत्ति इति अनुमिति करण ज्ञान प्रतिबन्धकत्वम् अस्ति इत्यतः तत्रापि समन्वयः भवति, अत्रापि च प्रकृते च समन्वयो भवति। यथा पर्वतो वह्निमान् प्रमेयत्वात्, अत्र प्रमेयत्वस्य मन्यभाववति ह्रदे विद्यमानत्वात्, अत्र तदेव स्वयमेव तैः क्रियते। द्वितीयमस्ति किम्? असाधारणः किं साधारण असाधारण अनुपसंहारी इत्युक्तं खलु। साधारणः सव्यभिचारः जातः, इदानीम् असाधारणः सव्यभिचारः उच्यते। अत्र किं सर्व सपक्ष विपक्ष व्यावृत्तः असाधारणः इति। सपक्षः विपक्षः नाम सपक्षः नाम किं, विपक्षः नाम किम् इति प्रायः यदि पूर्वं पठितं तर्हि अत्र स्मर्यते। सपक्षः नाम किम्? सपक्षः नाम महानसादि। तस्य लक्षणं पूर्वम् आगतम्। किं भो चिन्मया? पक्षयस्य हेतोः प्रतिपादनं क्रियते, सः हेतुः यस्मिन् विद्यते सः सपक्षः, यस्मिन् न विद्यते सः नाम संदिग्ध साध्यवान् सपक्षः इति। संदिग्ध साध्यवान् पक्षः। हाँ, संदिग्ध साध्यवान् पक्षः निश्चयेन यस्मिन् साध्यं विद्यते सः सपक्षः, यस्मिन् साध्यस्य अभावः सर्वदैव विद्यते सः विपक्षः। तस्य किञ्चित् लक्षणम् आगतं न्यायबोधिन्याम्। साध्यप्रकारक साध्यप्रकारक विशेष्यत्वं सपक्षत्वं, साध्याभावप्रकारक निश्चय विशेष्यत्वं विपक्षत्वं। पक्षत्वमित्यत्र साध्य प्रकारक संदेह विशेष्यत्वम्। अतः पूर्वतनीयं सम्यक् इतोपि तत्र परिश्रमः अपेक्षते। भवतु यत्किञ्चिद्वा स्मृतमिति तोषेण अग्रे गच्छामः। सर्व सपक्ष विपक्ष व्यावृत्तः। व्यावृत्तः नाम किम् इत्युक्तौ अविद्यमानः इत्यर्थः। नाम सपक्षेपि नास्ति विपक्षेपि नास्ति चेत्, सपक्षेपि नास्ति विपक्षेपि नास्ति चेत् सः हेतुः भवति किं विरुद्धः हेतुः इत्युच्यते, असाधारणः हेतुः इत्युच्यते। साधारणः नाम व्याप्तिप्रतिबन्धकम् एव खलु। व्याप्तिप्रतिबन्धकम् इत्येव न, साधारणः दोषः नाम साध्याभाववद्वृत्तिः साधारणः। पूर्वम् आगतं खलु, तत्र साध्याभाववद्वृत्तिः साधारणः मूले एव अस्ति। तत् ज्ञानं साधारणज्ञानं व्याप्तिज्ञानं प्रतिबध्नाति, नाम अनुमितिकरणं प्रतिबध्नाति इति ज्ञातव्यम्। इदानीं सर्वसपक्ष विपक्ष व्यावृत्तः सर्वसपक्ष तदेव विपक्ष इत्यपि अत्र वक्तुं शक्यते। व्यावृत्तः हेतुः असाधारणः, यथा शब्दः नित्यः शब्दत्वात् इति। शब्दः नित्यः शब्दत्वात्।
अत्र वस्तुगत्या नित्यः वा अनित्यः वा इति नैव ज्ञायते, शब्दः नित्यः वा अनित्यः वा इति नैव ज्ञायते, अतः शब्दः भवति पक्षः। हेतुः कथमस्ति? शब्दत्वात् इति। इदानीं शब्दत्वं कुत्र अस्ति? शब्दे एव अस्ति शब्दत्वं। नित्यः प्रकृते नित्यत्वं साध्यते, शब्दे नित्यत्वं साध्यते। तर्हि नित्यत्वं कुत्र निश्चितं? नित्यत्वं कुत्र निश्चितमस्ति? शब्दे हाँ नैयायिकमते नित्यत्वं कुत्र निश्चितं? कुत्र विद्यते नित्यत्वं? परमाणु परमाणुषु विद्यते। परमाणु आम् परमाणु। तत्र शब्दत्वम् अस्ति वा? नास्ति। नास्ति। नित्यत्व अभावः नाम अनित्यत्वम्। अनित्यत्वं कुत्र निश्चितम्? अनित्यत्वं परमाणु विहाय नाम ये स्थूल परमाणु विहाय इति न वक्तव्यं। तर्हि आकाशः अपि परमाणु भिन्नः एव, अत्र नित्यत्वमेव अस्ति। तर्हि ये अनित्याः घटादिषु यत्किञ्चित् घटादिषु अनित्यत्वं प्रसिद्धं, निश्चितं, प्रसिद्धमिति न वक्तव्यं, निश्चितं। तत्र शब्दत्वम् अस्ति वा? नास्ति। तर्हि सपक्षः नाम कः? साध्यप्रकारक निश्चय विशेष्यः, नाम नित्यत्वरूप साध्यप्रकारक निश्चय विशेष्यः भवति परमाणुः। नाम परमाणुर्नित्यः इति ज्ञाने नित्यत्वं प्रकारः परमाणुः विशेष्यः अथवा, अतः नित्यत्वप्रकारक निश्चय विशेष्यत्वं परमाणु अस्ति। एवं घटः अनित्यः इति निश्चयः, तत्र अनित्यत्वं प्रकारः घटः विशेष्यः, अतः अनित्यत्वप्रकारक निश्चय विशेष्यत्वं घटे आयातम्। अतः सपक्षः परमाणुवादी, विपक्षः घटादिः। अत्र शब्दत्वं नास्ति। किमर्थं? शब्दत्वं शब्दे एव विद्यते। अतः अस्मिन् हेतौ सपक्ष विपक्ष व्यावृत्तत्वं नाम अविद्यमानत्वं वृत्तित्वाभावः, सपक्ष विपक्ष निरूपित वृत्तित्वाभावः इति इदम् अत्र प्रसिद्ध्यति। यथा शब्दः नित्यः शब्दत्वात्, अत्र शब्दत्वं हि सर्वेभ्यः नित्येभ्यः व्यावृत्तम् अनित्येभ्यश्च व्यावृत्तम् इत्यपि अस्ति पाठः। नित्येभ्यः अनित्येभ्यो व्यावृत्तं शब्दमात्रवृत्ति इति अधः पश्यामः। अत्र विपक्षः नाम जन्यानि सर्वाण्यपि स्वीकर्तुं खलु, जन्यत्वेन निश्चितानि सर्वाणि। तर्हि शब्दः अपि जन्यः, अतः न न न न न एतावता किञ्चित् उच्चैः वदतु। शब्दः जन्यः खलु, तत्रापि जन्यः खलु नाम जन्यः इति भवता निश्चितम्। एतावता यदा शब्दस्य पक्षत्वं नाम किम्? सन्देहविशेष्यत्वं नाम तत्र यदा शब्दे नित्यत्वं वा अनित्यत्वं वा अस्ति इति नैव निश्चितं तदेव खलु शब्दस्य पक्षत्वं। तर्हि तस्याम् अवस्थायां तत्र जन्यत्वं न निश्चितम्। अवगतं वा? अवगतं वा? आम् अवगतम्। तर्हि अतः एव शब्दस्य पक्षत्वात् प्रकृते शब्दमात्रवृत्तिः प्रकृते हेतुः अस्ति, शब्दश्च पक्षः अस्ति। पक्षः नाम अत्र आशयः कः? तत्र साध्यं न निश्चितम् इत्याशयः। अतः अनित्यत्वस्य नाम सपक्षः शब्दः अपि भवति, शब्दे अस्ति खलु इति अत्र नैव वक्तुं शक्यते। इदानीं न्यायबोधिन्यां कथमस्ति? निश्चित साध्यवद् व्यावृत्तत्वे सति निश्चित साध्याभाववद् व्यावृत्तत्वम् असाधारणत्वम्। नाम निश्चितं यत् साध्यवत् तद् व्यावृत्तत्वं नाम तन्निरूपित वृत्तित्वाभाववत्वम्। नाम साध्यप्रकारक निश्चय विशेष्य निरूपित वृत्तित्वाभाववत्वे सति, अथवा निश्चितं यत् साध्याभाववत् निश्चय विषयीभूतं यत् साध्याभाववत् तन्निरूपित वृत्तित्वाभाववत्वम् इदम् असाधारणत्वम्।
हेतौ साध्यवत् वृत्तित्वे निश्चिते साध्यवद् व्यावृत्तत्व रूप व्याप्तिज्ञान प्रतिबंधः। नाम हेतुव्यापक साध्य सामानाधिकरण्यम् इति व्याप्तिज्ञानम् उच्यते खलु। नाम इदम् असाधारण्यज्ञानं कुत्र प्रतिबन्धकम् इति पुनः सर्वदा तद् यदा ज्ञायते दोषः तद् ज्ञानेन अनुमितिः प्रतिबध्यते वा अथवा व्याप्तिज्ञानं वा किं प्रतिबध्यते तत्रापि कस्मिन् अंशे तस्य प्रतिबन्धः इत्यपि चिन्तनीयमस्ति। इदानीं हेतुव्यापक साध्य सामानाधिकरण्यं खलु सिद्धान्तव्याप्तिर्नाम। तत्र साध्य सामानाधिकरण्यं नाम साध्यवन्निरूपित वृत्तित्वम् इति अस्ति। तथा च हेतुः साध्यवन्निरूपित वृत्तिः इत्याकारक ज्ञानं प्रति हेतुः साध्यवन्निरूपित वृत्तित्वाभावः इति ज्ञानं प्रतिबन्धकं वा न वा। तथा प्रकृते स्वीकृत्य उच्यते हेतौ साध्यवद् वृत्तित्वे निश्चिते साध्यवद् साध्यवद् अवृत्तित्वे क्षम्यतां नाम तदेव व्यावृत्तत्वं नाम किं साध्यवद् अवृत्तित्वं हेतौ साध्यवद् अवृत्तित्वे निश्चिते साध्यवद् वृत्तित्व रूप व्याप्ति ज्ञान प्रतिबन्धः फलम्। तथा च हेतुः साध्यवद् वृत्तिः इति ज्ञानं प्रति हेतुः साध्यवद् अवृत्तिः इति ज्ञानं प्रकृते प्रतिबन्धकं भवति इत्यतः एवं रीत्या प्रकृते किम् असाधारण्य निश्चयः प्रतिबन्धकं भवति इति उच्यते। अनुपसंहारणं लक्ष्यते हेतु प्रतिबन्धकं वा व्याप्ति ज्ञान प्रतिबन्धकं हेतु व्यापक साध्य सामानाधिकरण्यम् इति उच्यते खलु व्याप्तिः सिद्धान्त व्याप्तिः। अत्र साध्य सामानाधिकरण्यं नाम साध्यवद् वृत्तित्वं नाम साध्याधिकरण वृत्तित्वं तमंशं प्रतिबध्नाति। तमंशम् आम् आम् ज्ञायते। अनन्तरम् अन्वय व्यतिरेक दृष्टान्तरहितोनुपसंहारी अन्वय व्यतिरेक दृष्टान्तरहितः अन्वय दृष्टान्तं व्यतिरेक दृष्टान्तम् इत्यस्ति। यत्र साध्यः निश्चीयते तद्भवति अन्वय दृष्टान्तं यत्र साध्यः भावः निश्चीयते तद्भवति व्यतिरेक दृष्टान्तं नाम सपक्ष विपक्ष इति वक्तुं शक्यते। तद् नास्ति अत्र सपक्षः अपि नास्ति विपक्षः अपि न सम्भवति अत्र। यथा सर्वम् अनित्यं प्रमेयत्वात् इति अत्र सर्वम् अनित्यं सर्वं नाम जगत् सर्वम् अत्र पक्षं कृतं पक्षीकृतं। तर्हि किमपि न निश्चितम् अनित्यं वा नित्यं वा इति किमपि न ज्ञायते जगत् सर्वं तदवस्थायां प्रमेयत्वात् इति किमपि साध्यते। सर्वम् अनित्यं प्रमेय अत्र वस्तुगत्या अन्येपि दोषाः सम्भवन्ति प्रकृते तु वक्तव्यं तु अस्ति अनुपसंहारित्वं प्रकृते अत्र सर्वस्यापि पक्षत्वात् दृष्टान्तो नास्ति इति तदेव उच्यते। अनुपसंहारणं लक्षयति अन्वयेति उभय दृष्टान्ताभावात् अन्वय व्याप्ति ज्ञान व्यतिरेक व्याप्ति ज्ञान उभय सामग्री नास्ति उभय सामग्री अपि नास्ति। किंचित् विशेष्यक निश्चय अविषय साध्यकत्वे सति किंचित् विशेष्यक निश्चय अविषय साध्याभावकत्वमेव अनुपसंहारित्वं किमपि नास्ति। पूर्वं सपक्षः नाम साध्य प्रकारक निश्चय विशेष्यत्वम् इत्यागतं खलु। इदानीम् अयं निश्चयः यः अस्ति तस्मिन् निश्चये विशेष्यः कश्चित् नैव अस्ति चेत् नाम साध्य प्रकारक किंचित् विशेष्यक निश्चय अविषय साध्यकत्वं नाम यत्किंचित् विशेष्यक न तत्सर्वं मास्तु इदानीं तत्सर्वं नैव चिन्तनीयम्। नाम अन्वय दृष्टान्तं नाम किं यत्र साध्यस्य निश्चयः भवति तद्भवति अन्वय दृष्टान्तं। व्यतिरेक दृष्टान्तं नाम यत्र साध्याभावः निश्चितः भवति इति खलु। नाम अन्वय दृष्टान्तस्थले अन्वय दृष्टान्तम् इदानीम् एकं स्वीकुर्मः। वह्निमान् धूमादित्यत्र किं महानसः भवति अन्वय दृष्टान्तं व्यतिरेक दृष्टान्तं भवति जलह्रदः। तत्र किमस्ति महानस विशेष्यक वह्नि प्रकारक निश्चयः जलह्रद विशेष्यक वह्न्यभाव प्रकारक निश्चयः इति इदं प्रसिद्ध्यति। अतः तत्र किमस्ति किंचिद् विशेष्यक महानस विशेष्यक निश्चय विषय निश्चयः नाम कः महानसः वह्निमत् इति निश्चयः। महानस विशेष्यक निश्चय विषयः विषयीभूतं साध्यं किं वह्निः
तत्कत्वं तत्कत्वं नाम तत्सम्बन्धः तत्सम्बन्धित्वम् इति प्रकृते तत्कत्वं नाम तत्सम्बन्धित्वं परम्परा सम्बन्धः अत्र अभिप्रेयतः तत्कत्वं हेतौ अस्ति तत्सम्बन्धः तत्कत्वं तादृश कुत्र साध्य हेतु सम्बन्धः हेतौ अस्ति हेतुः अस्ति एवमेव किञ्चित् विशेष्यक महानस जलह्रद विशेष्यक वन्यभाव प्रकारक निश्चयः अस्ति वा न वा वन्यभाववान् जलह्रदः इति निश्चयः अस्ति अतः किञ्चित् विशेष्यक निश्चय विषयीभूतः यः साध्याभावः वन्यभावः तत्कत्वम् अपि तत्र जलह्रदे धूमरूपहेतौ अस्ति इदम् अवगतं वा आम् अवगतम् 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 इदमेव किञ्चित् विशेष्यक किम् इदं किञ्चित् विशेष्यक निश्चय विषय साध्यकत्वं किञ्चित् विशेष्यक निश्चय विषय साध्याभावकत्वं नाम इदं द्वयं नास्ति अत्र किञ्चित् विशेष्यक निश्चय अविषय साध्यकत्वम् इत्युक्तं पश्यन्तु पूर्वं तु किञ्चित् विशेष्यक निश्चय विषय साध्यकत्वं निरूपितं मया इदानीं तत्रैव निश्चय अविषय साध्यकत्वं निश्चय अविषय साध्याभावकत्वं नाम यत्किञ्चित् विशेष्यक साध्य प्रकारक निश्चयो वा यत्किञ्चित् विशेष्यक साध्याभाव प्रकारक निश्चयो वा यत्र न संभवति इत्यर्थः यदि संभवति चेत् तदा दृष्टान्तं प्रसिद्ध्यति अन्वय दृष्टान्तं व्यतिरेक दृष्टान्तं च प्रसिद्ध्यति यदि नास्ति इत्युच्यते तर्हि अन्वय दृष्टान्तं व्यतिरेक दृष्टान्तं च नास्ति इत्यर्थः तदेव अत्र उच्यते इदानीं अन्वय दृष्टान्तः नास्ति व्यतिरेक दृष्टान्तश्च नास्ति किमर्थं व्यतिरेक दृष्टान्तश्च नास्ति किञ्चित् विशेष्यक निश्चय विषय साध्यं यदि प्रसिद्ध्यति तदा अन्वय दृष्टान्तः अस्ति इत्यर्थः निश्चय अविषय साध्यकत्वम् इति यदा उच्यते अविषयक साध्यकत्वम् इदानीं नास्ति इत्यर्थः नाम अन्वय व्यतिरेक दृष्टान्त अविषय साध्यकत्वं नाम निश्चय साध्य विशेषकत्वमेव अविषय साध्यकत्वं नाम साध्य तादृश सम्बन्धः इत्यर्थः तावदेव आम् किञ्चित् विशेष्यक साध्य प्रकारक निश्चयः न प्रसिद्धः प्रकृते पश्यन्तु सर्वम् अनित्यं प्रमेयत्वादिति स्वीकृतम् अत्र अनित्यत्वं साध्यम् अनित्यत्वं वा नित्यत्वं वा अनित्यत्वाभावः नाम नित्यत्वं साध्यं साध्याभावः साध्यम् अनित्यत्वं साध्याभावः नित्यत्वम् इदं द्वयमपि क्वचित् नैव निश्चितं किमर्थं सर्वस्यापि पक्षत्वात् जगत् सर्वमपि पक्षत्वात् तर्हि इदं ज्ञानं कुत्र प्रतिबन्धकं भवति इति चेत् एतद् ज्ञानस्य व्याप्ति संशय जननद्वारा व्याप्ति ज्ञान प्रतिबन्धः फलम् व्याप्ति संशयः इदानीं व्याप्तेः निश्चयः कदा संभवति इदानीं पूर्वं यदा दृष्टं किं भूयोदर्शनेन किं यत्र धूमस्तत्राग्निरिति भूयोदर्शनेन महानसादौ वह्निव्याप्तिं गृहीत्वा इति पूर्वम् उक्तं तथा च क्वचित् स्थलविशेषे तत्र व्याप्तिः गृहीता पूर्वं नाम निश्चिता इत्यर्थः गृहीता नाम निश्चिता तर्हि व्याप्ति निश्चयः अपेक्षते तत्र व्याप्ति निश्चयं प्रति तत्र दृष्टान्तम् अत्यन्तम् उपकारी भवति अन्वय व्याप्तो अन्वय दृष्टान्तं व्यतिरेक व्याप्तो व्यतिरेक दृष्टान्तम् अत्यन्तम् उपकारी भवति तर्हि यदा तु दृष्टान्तमेव नास्ति तर्हि व्याप्तेः निश्चयः न भवति किन्तु व्याप्तेः संशयः एव भवति यदि व्याप्तेः संशयः भवति चेत् व्याप्ति संशयः व्याप्ति निश्चयं किं नैव व्याप्ति संशयः अपि व्याप्ति ज्ञानं प्रतिबध्नाति किमर्थं व्याप्ति निश्चयः अपेक्षते व्याप्ति संशयेन अनुमितिर्न भवति कदाचित् अवगतं वा आम् आचार्य अवगतम् अत्र किञ्चित् अन्यदपि लक्षणम् उच्यते अन्वय व्यतिरेक दृष्टान्त रहितत्वम् इति एकं लक्षणम् उक्तं वस्तुतस्तु इत्यादिना वस्तुतस्तु अत्यन्ताभावाप्रतियोगि साध्यादिकमेव अनुपसंहारित्वमिति बोध्यं नाम
केवलान्वयि साध्यादिकत्वमेव अनुपसंहारित्वम् इत्यपि अत्र लक्षणम् उच्यते। अत्यन्ताभाव अप्रतियोगी नाम केवलान्वयि इत्यर्थः। केवलान्वयि साध्यादिकत्वमेव अनुपसंहारी नाम यस्मिन् सर्वस्य पक्षत्वमुक्त्वा केवलान्वयिनः धर्मस्य यदा साध्यत्वम् अभिप्रीयते तदा अपि अनुपसंहारी अत्र दोषः अनुपसंहारित्वरूपदोषो भवति इति। अस्य उपरि वस्तुगत्या इतोपि किञ्चित् विवरणं भवति, तथापि अत्र मास्तु, अनन्तरं पश्यामः। इदानीम् अन्वयव्यतिरेकदृष्टान्तरहितत्वम् इत्यत्रैव किञ्चिदिव तत्र अभ्यासः भवतु, किञ्चित् तत्रैव किञ्चित् विचारं कुर्वन्तु यथाशक्ति। तर्हि इदमलम् अत्र त्रिविधमपि जातं, व्यभिचार प्रभेदानां त्रयाणामपि लक्षणं जातं। यथाशक्ति सर्वदा उच्यते अभ्यासः यथाशक्ति कुर्वन्तु इति।